भूतयोनिः स सर्वज्ञोऽक्षरोऽक्षर परात्परः अकारादिपदज्ञेयव्यूह तारार्थभूरुषः मनोमयामृतो नन्दमयो दगर रूपत्र न्यासविद्या वेद्यरूपः आदित्यान्तर्हिरण्मयः इतन्त्र आत्मोत्कीतादिप्रतीको वासनान्वयी मधुवेद्यो वासनीयो गायत्रीत्या नकोचरः दिव्यकौशेय सज्योतिः साण्डिल्यो भातिवीक्षितः संवर्गवेद्या वेद्यात्मा तच्छोड सकलं परम् उपकोसलवेद्येक्ष्यः पञ्चाज्ञात्मशरीरगः वैश्वानरः सद्भूमास जगत्कर्मादिभूरुषः मूर्धमूर्धभृङ्ग सर्वप्रेष्ठोऽन्य प्रियताकरः सर्वान्तरसापरोक्षचान्तर्यां यमृतो नगः अकर्नामादित्यरूपचाहन्नामाक्षी संश्रितः चतुर्य गायत्र्यर्थस्य यतो भात्याभ्ययसत्वभुः चन्द्रादिसायुज्य पूर्व मोक्षधन्यासकोचरः न्यासनास्या नप्योभेद प्रारब्धांसो महतयः अवतार रहस्यादि ज्ञाने प्रारब्धनाशनः स्वेन स्वार्थं परेणाभिकृतेन यासे बलप्रदः असाहसो नवाय श्रीः ससहायः श्रियैव सन् श्रीमान्नारायणो वासुदेव्यो यद्विष्णुरुत्तमः ॐ इति तं परमं गुह्यं सर्वपापप्रणाशनम् वागेशनामसाहस्रं वत्सति विहितं मया य इदं शृणुयात् भक्त्या श्रावयित्वा स्वयं पठेत् नासौ प्राप्नोति तुरितः मुद्रस किञ्चन तदिदं प्रजपन् स्वामी विद्याधीशो हयाननः क्षत्रियस्येन्महारुद्रो विक्रमाक्रान्त सर्वभूः महोतारो महाकीर्तिर्महितो विजयी भवेत् ऊर्जसी तुरुय सोदनतान्यः सम्पृत्तिमान् अशेष भोग सम्भूतो धनातीव समो भवेत् शृणुयादेव वृषलः स्वयं विप्र सुभोजितः महिमानमवाप्नोति महितैश्वर्य भाचनम् श्रीमतो हयशीर्षस्य नाम्नां सहस्रमुत्तमम् शृण्वन् पठन्नभिनरः सर्वान् कामानवाप्नुयात् धर्मार्थकामसन्तानवाक्यारोग्योत्तमायुषाम् प्राप्नोति
आपणे परमो केतुः स्तवराजो यमत्पुदः हयग्रीवे परं भक्तिमुत्वहन्य इमं पढे त्रिसन्ध्यं नियतसुत्तः शोभवर्गाय कल्पते त्रिः पठन्नाम सहस्रं प्रत्यहं वागति सितुः महतीं कीर्तिमाप्नोति निसीमां स्थेयसीं प्रियां वीर्यं बलं पदित्वञ्चमेधा श्रद्धा बलोन्नतिः सारस्वत संसृतिं च भव्यान् भोग्यान् नतान् सुतान् अभिरूपां बतुं सात्वीं सुकृतस्य हि दक्षिणः ब्रह्मविद्या प्रवचनैः कालक्षेपं च सन्ततम् हयग्रीव बदाम्बोजसलिलस्य नुकूलतः लपेत निर्मलं शान्तो हंसो भासनतत्परः श्रीमत्परमहंसस्य चित्तोल्लास न सत्विधो इतं तु नाम्नां सागर श्रमिष्टसाद नमोत्तमम् पापि पापात् विमुक्तः स्यात् रोगी रोगात् विमुच्यते बद्धो बन्धान् विमुच्यते भीतो भीतिर्विमुच्यते मुक्तो दरिद्रो दारिद्र्यात् भवेत् पूर्णमनोरथः आभन्न